કલશ પૂજનમ. ડાબી બાજુએ તાંબાના કળશનું સ્થાપન કરો. કળશના કંઠે સૂત્ર બાંધી કળશ ઉપર શ્રીફળ મૂકીને ચંદન, ચોખા અને પુષ્પ વડે કળશનું પૂજન કરવું. कलशस्य मुखे विष्णु कंठे रुद्र समाश्रित मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृता कुक्षो तु सागरा सर्वे सप्तद्वीपा वसुन्धरा अंगेश्च सहिता सर्वे कलशाम्बु समाश्रिता गायत्री चैव सावित्री शान्ति पुष्टिकरी तथा आयान्तु देव पूजार्थं दुरितक्षयकारका त्वत्तो हि सर्वतीर्थानि देवाः सर्वे त्वयि स्थिता त्वयि तिष्ठन्ति सर्वाणि यतः कामः फलप्रदा गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु उन्मत्त गंगा सरयू च गेला श्रीगोंडरी उंड सरस्वती च सर्वाणि तीर्थानि हरिकृतानि आयान्तपोऽस्मिन् सन्निधिं कुरु च. ધેનુ મુદ્રા દર્શાવો. કુર્મ મુદ્રાનું આચ્છાદન કરો.